अथ श्रीवेङ्कटेश्वराष्टोत्तरशतनामस्तोत्रम्। ॐ श्रीवेङ्कटेश श्रीनिवासो लक्ष्मीपतिरनामयः अमृतांशो जगद्वन्द्यो गोविन्दः शाश्वतः प्रभुः। शेषाद्रिनिलयो देवः केशवो मधुसूदनः अमृतो माधवः कृष्णः श्रीहरेर्ज्ञानपञ्जरः। श्रीवत्सवक्षः सर्वेशो गोपालः पुरुषोत्तमः गोपीश्वरः परञ्ज्योतिर्वैकुण्ठपतिरव्ययः। सुधातनूर्यादवेन्द्रो नित्ययौवनरूपवान् चतुर्वेदात्मको विष्णुरच्युतः पद्मिनीप्रियः। धरापतिः सुरपतिर्निर्मलो देवपूजितः चतुर्भुजश्चक्रधरस्त्रिधामा त्रिगुणाश्रयः। निर्विकल्पो निष्कलङ्को निरातङ्को निरञ्जनः। निराभासो नित्यतृप्तो निर्गुणो निरुपद्रवः। गदाधरशार्गपाणिर्नन्दकी शङ्खधारकः। अनेकमूर्तिरव्यक्तः कटिहस्तो वरप्रदः। अनेकात्मा दीनबन्धुरार्तलोकाभयप्रदः। आकाशराजवरदो योगिहृत्पद्ममन्दिरः। दामोदरो जगत्पालः पापघ्नो भक्तवत्सलः। त्रिविक्रमः शिंशुमारो जटामकुटशोभितः। शङ्खमध्योल्लसन्मञ्जु किङ्किणाढ्यकरण्डकः। नीलमेघश्यामतनुर्बिल्वपत्रार्चनप्रियः। जगद्व्यापी जगत्कर्ता जगत्साक्षी जगत्पतिः। चिन्तार्थप्रदो जिष्णुर्दाशार्हो दशरूपवान्। देवकीनन्दनः शौरिर्हयग्रीवो जनार्दनः। कन्याश्रवणतारेज्यः पीताम्बरधरो नगः। वनमाली पद्मनाभो मृगयासक्तमानसः। अश्वारूढः खड्गधारी धनार्जनसमुत्सुकः। घनसारलसन्मध्य कस्तूरीतिलकोज्ज्वलः। सच्चिदानन्दरूपश्च जगन्मङ्गलदायकः। यज्ञरूपो यज्ञभोक्ता चिन्मयः परमेश्वरः। परमार्थप्रदः शान्तः श्रीमान् दोर्दण्डविक्रमः। परात्परः परब्रह्म श्रीविभुर्जगदीश्वरः। एवं श्रीवेङ्कटेशस्य नाम्नाम् अष्टोत्तरं शतम्। पठतां शृण्वतां भक्त्या सर्वाभीष्टप्रदं शुभम्। त्रिसन्ध्यं यः पठेन्नित्यं सर्वान् कामानवाप्नुयात्। इति श्रीवेङ्कटेश्वर अष्टोत्तरशतनामस्तोत्रम्।